नारण्या ग्राम्याश्च ये तस्मादज्ञा सर्वहृतऋचाः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजो तस्मादजायत तस्मादस्वा अजायन्त ये केचो भयादतः गावो जज्ञिरे तस्मात् तस्माज्जाता अजाभयः तं यज्ञं बर्हिः क्षिप्रौ क्षन्नपुरुषं जातमग्रतः तेन देवा अयजन्त सद्य ऋखयसजे यदपुरुषं व्यदधुः कतिधव्यकल्पयन्न मुखं किमस्या सित किं बाहु किमूरु पादा उच्यते ब्रह्मण्योऽस्य मुखमासित बाहुराजन्यः कृतः उरो तदस्य जद्वैश्यः पद्भ्यां गुमायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यम् आसीदन्तरिक्षगुं शिष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्न जदपुरुषेण हविषा देव यज्ञमतन्वत वसन्तोऽस्यासि दर्जं गृह्म इध्मः शरद्धभिः सप्तास्यासन् परिधयश्रीः शब्दसमिधः कृताः देव दज्ञयं तन्वान अबघ्नन् पुरुषं पशुं यज्ञेन यज्ञमयजं तदेव स्थानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः शचन्द यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भृतः पृथिवैरसश्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमे तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् तमेव विद्युत्वाति मृत्युमेति नन्यः पन्था विद्यते यनाय।